अस्य श्री गुरुगीतास्तोत्रमाला मन्त्रस्य भगवान् सदाशिवः ऋषिः विराटछन्दः श्रीगुरुपरमात्मा देवता हम बीजं सह शक्तिः सोऽहं कीलकं श्रीगुरुकृपाप्रसादसिद्ध्यर्थे जपे विनियोगः। अथ प्रथमोऽध्यायः। अचिन्त्याव्यक्तरूपाय निर्गुणाय गुणात्मने समस्तजगदाधार मूर्तये ब्रह्मणे नमः। ऋषयः ऊचुः सूत सूत महाप्राज्ञ निगमागमपारग गुरुस्वरूपमस्माकं ब्रूहि सर्वमलापहम्। यस्य श्रवणमात्रेण देहि दुःखाद्विमुच्यते येन मार्गेण मुनयः सर्वज्ञत्वं प्रपेदिरे। यत्प्राप्य न पुनर्याति नरः संसारबन्धनं तथाविधं परं तत्त्वं वक्तव्यमधुना त्वया। गुह्याद्गुह्यतमं सारं गुरुगीता विशेषतः त्वत्प्रसादाच्च श्रोतव्या तत्सर्वं ब्रूहि सूतनः। इति सम्प्रार्थितः सूतो मुनिसङ्घैर्मुहुर्मुहुः कुतूहलेन महता प्रोवाच मधुरं वचः। सूत उवाच शृणुध्वं मुनयः सर्वे श्रद्धया परया मुदा वदामि भवरोगघ्निं गीतां मात्रस्वरूपिणीं। पुरा कैलासशिखरे सिद्धगन्धर्वसेविते तत्र कल्पलता पुष्पमन्दिरे अत्यन्तसुन्दरे व्याघ्राजिने समासीनं शुकादिमुनिवन्दितं बोधयन्तं परं तत्त्वं मध्ये मुनिगणं क्वचित् प्रणम्रवदना शश्वन् नमस्कुर्वन्तमादरात्। दृष्ट्वा विस्मयमापन्ना पार्वती परिपृच्छति। पार्वत्युवाच ॐ नमो देवदेवेश परात्पर जगद्गुरु त्वां नमस्कुर्वते भक्त्या सुरासुरनरः सदा। विधिविष्णु महेन्द्राधैर्वन्द्यः खलु सदा भवान् नमस्करोषि कस्मै त्वं नमस्काराश्रयः किल। भगवन् सर्वधर्मज्ञ व्रतानां व्रतनायकं ब्रूहीमि कृपया शम्भो गुरो माहात्म्यमुत्तमम्। इति सम्प्रार्थितः शश्वन् महादेवो महेश्वरः आनन्दभरितः स्वान्ते पार्वतीमिदमब्रवीत्। श्रीमहादेव उवाच न वक्तव्यमिदं देवि रहस्यातिरहस्यकं न कस्यापि पुरा प्रोक्तं त्वद्भक्त्यर्थं वदामि तत्। मम रूपासि देवी त्वम् अतस्तत्कथयामि ते। लोकोपकारकः प्रश्नो न केनापि कृतः पुरा। यस्य देवे परा भक्तिर्यथा देवे तथा गुरौ तस्यैति कथितायर्थाः प्रकाशन्ते महात्मनः। यो गुरुः स शिवः प्रोक्तो यः शिवः स गुरुः स्मृतः। विकल्पं यस्तु कुर्वीत स नरो गुरुतल्पगः। वेदशास्त्रपुराणानि चेतिहासादिकानि च मन्त्रयन्त्रविद्यादीनि मोहनोच्चाटनादिकं शैवशाक्तागमादीनि हन्ये च बहवो मतः। अपभ्रंशः समस्तानां जीवानां भ्रान्तचेतसां जपस्तपोव्रतं तीर्थं यज्ञोदानं तथैव च गुरुतत्त्वमविज्ञाय सर्वं व्यर्थं भवेत् प्रिये। गुरुबुद्ध्यात्मनो नान्यत् सत्यं सत्यं वरानने तल्लभार्थं प्रयत्नस्तु कर्तव्यश्च मनीषिभिः। गूढाविद्या जगन्माया देहश्चाज्ञानसम्भवः विज्ञानं यत्प्रसादेन गुरुशब्देन कथ्यते। देहि ब्रह्म भवेद्यस्मात् त्वत्कृपार्थं वदामि तत्। सर्वपापविशुद्धात्मा श्रीगुरुः पादसेवनात् शोषणं पापपङ्कस्य दीपनं ज्ञानतेजसः
गुरुः पादोदकं सम्यक् संसारार्णवतारकम् अज्ञानमूलहरणं जन्मकर्मनिवारकं ज्ञानवैराग्यसिद्ध्यर्थं गुरुपादोदकं पिबेत् स्वदेशिकस्यैव च नाम कीर्तनं भवेदनन्तस्य शिवस्य कीर्तनं स्वदेशिकस्यैव च नाम चिन्तनं भवेदनन्तस्य शिवस्य चिन्तनं काशीक्षेत्रं निवासश्च जाह्नवीचरणोदकं गुरुर्विश्वेश्वरः साक्षात् तारकं ब्रह्मनिश्चयः गुरुसेवागया प्रोक्ता देहस्यादक्षयो वटः तत्पादं विष्णुपादं स्यात् तत्र दत्तमनस्ततं गुरुवक्त्रे स्थितं ब्रह्म प्राप्यते तत्प्रसादतः गुरुर्ध्यानं सदा कुर्यात् पुरुषं स्वैरिणी यथा स्वाश्रमं च स्वजातिं च स्वकीर्तिं पुष्टिवर्धनम् एतत् सर्वं परित्यज्य गुरुमेव समाश्रये गुरुवक्त्रे स्थिता विद्या गुरुभक्त्या च लभ्यते त्रैलोक्ये स्फुटवक्तारो देवर्षि पितृमानवः गुकारश्चान्धकारो हि ऋकारस्तेज उच्यते अज्ञानग्रासकं ब्रह्म गुरुरेव न संशयः गुकारश्चान्धकारस्तु ऋकारस्तन्निरोधकृत् अन्धकारविनाशित्वात् गुरुरित्यभिधीयते गुकारश्च गुणातीतो रूपातीतो ऋकारकः गुणरूपविहीनत्वात् गुरुरित्यभिधीयते गुकारः प्रथमो वर्णो मायादिगुणभासकः ऋकारो अस्ति परं ब्रह्म मायाभ्रान्तिविमोचकं सर्वश्रुतिशिरोरत्न विराजितपदाम्बुजं वेदान्तार्थप्रवक्तारं तस्मात् सम्पूजयेत् गुरुं यस्य स्मरणमात्रेण ज्ञानमुत्पद्यते स्वयं सः एव सर्वसम्पत्तिः तस्मात् सम्पूजयेत् गुरुं संसारवृक्षमारूढाः पतन्ति नरकार्णवे यस्तान्नुधरति सर्वान् तस्मै श्रीगुरुवे नमः एक एव परो बन्धुर्विषमे समुपस्थिते गुरुः सकलधर्मात्मा तस्मै श्रीगुरुवे नमः भवारण्यप्रविष्टस्य दिग्मोहभ्रान्तचेतसः येन सन्दर्शितः पन्थः तस्मै श्रीगुरुवे नमः तापत्रयाग्नितप्तानाम् अशान्तप्राणिनां भुवि गुरुरेव परा गङ्गा तस्मै श्रीगुरुवे नमः सप्तसागरपर्यन्तं तीर्थस्नानफलं तु यत् गुरुपादपयोबिन्दुः सहस्रांशेन तत्फलं शिवेरुष्टे गुरुस्त्राता गुरौरुष्टेन कश्चन लब्ध्वा कुलगुरुं सम्यक् गुरुमेव समाश्रयेत् गुकारं च गुणातीतं ऋकारं रूपवर्जितं गुणातीतं रूपं च यो दद्यात् स गुरुः स्मृतः अत्रिनेत्रः शिवः साक्षात् द्विबाहुश्च हरिः स्मृतः यो वचतुर्वदनो ब्रह्मा श्रीगुरुः कथितः प्रिय देवकिन्नरगन्धर्वाः पितृयक्षास्तु तुम्बरु मुनयोऽपि न जानन्ति गुरुशुश्रूषणे विधिं तार्किकाश्छान्दसाश्चैव देवज्ञः कर्मठः प्रिय लौकिकास्तेन जानन्ति गुरुतत्त्वं निराकुलं महाहङ्कारगर्वेण तपोविद्याबलेन च भ्रमन्ति तस्मिन् संसारे घटीयन्त्रं तथा पुनः यज्ञिनोऽपि न मुक्ताः स्युः न मुक्ताः योगिनस्तथा तापसापि नो मुक्ता गुरुतत्त्वात् पराङ्मुखः न मुक्तास्तु गन्धर्वः पितृयक्षास्तु चारणः ऋषयः सिद्धदेवाद्यः गुरुसेवापराङ्मुखः अथ द्वितीयोऽध्यायः ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं गगनसदृशं तत्त्वमस्यादिलक्ष्यं
एकं नित्यं विमलमचलं सर्वधी साक्षिभूतं भावातीतं त्रिगुणरहितं सद्गुरुं तं नमामि। गुरूपदिष्टमार्गेण मनः शुद्धिं तु कारयेत् अनित्यं खण्डयेत् सर्वं यत्किञ्चिदात्मगोचरं किमत्र बहुनोक्तेन शास्त्रकोटिशतैरपि दुर्लभा चित्तविश्रान्ति विना गुरुकृपां परां करुणाखड्गपातेन चित्वा पाशाष्टकं शिशुः सम्यगानन्दजनकः सद्गुरुसोऽभिधीयते। एवं श्रुत्वा महादेवी गुरुनिन्दां करोति यः स याति नरकान् घोरान् यावच्चन्द्रदिवाकरौ यावत्कल्पान्तको देहस्तावद्देवी गुरुं स्मरेत्। गुरुलोपो न कर्तव्यः स्वच्छन्दो यदि वा भवेत् हुङ्कारेण न वक्तव्यं प्राज्ञशिष्यः कदाचन गुरुरग्रे न वक्तव्यम् असत्यं तु कदाचन। गुरुं त्वङ्कृत्य हुङ्कृत्य गुरुसान्निध्यभाषणः अरण्ये निर्जले देशे सम्भवेद् ब्रह्मराक्षसः। अद्वैतं भावये नित्यं सर्वावस्थासु सर्वदा कदाचिदपि नो कुर्यात् अद्वैतं गुरुसन्निधौ। दृश्यविस्मृतिपर्यन्तं कुर्याद् गुरुपदार्चनं तादृशस्यैव कैवल्यं न च तद्व्यतिरेकिणः। अपि सम्पूर्णतत्त्वज्ञो गुरुत्यागी भवेद्यदा भवत्येव हितस्यान्तकाले विक्षेपमुत्कटं गुरौ सति स्वयं देवी परेषां तु कदाचन उपदेशं न वै कुर्यात् तदा चेद्राक्षसो भवेत्। न गुरुराश्रमे कुर्यात् दुष्पानं परिसर्पणं दीक्षाव्याख्या प्रभुत्वादि गुरुराज्ञां न कारयेत्। नोपाश्रमं च पर्यङ्कं न च पादप्रसारणं नाङ्गभोगादिकं कुर्यान् न लीलामपरामपि गुरूणां सद्सद्वापि यदुक्तं तन्न लङ्घयेत्। कुर्वाणाज्ञां दिवारात्रौ दासवन्निवसेद् गुरौ अदत्तं न गुरुर्द्रव्यम् उपभुञ्जीत कर्हिचित् दत्तं च रङ्कवद्ग्राह्यं प्राणोपेतेन लभ्यते। पादुकासनशय्यादि गुरुणा यदभीष्टितं नमस्कुर्वीत तत्सर्वं पादाभ्यां न स्पृशेत् क्वचित्। गच्छतः पृष्ठतो गच्छेत् गुरुछायां न लङ्घयेत्। नोल्बणं धारये द्वेषं नालङ्कारांस्ततोल्बणान् गुरुनिन्दाकरं दृष्ट्वा धावयेदथवा सयेत्। स्थानं वा तत्परित्याज्यं जिह्वाच्छेदाक्षमो यदि। मुनिभिः पन्नगैर्वापि सुरैर्वा शापितो यदि कालमृत्युभयाद्वापि गुरुः सन्त्राति पार्वती। विजानन्ति महावाक्यं गुरुश्चरणसेवया ते वै सन्न्यासिनः प्रोक्ता इतरे वेषधारिणः। नित्यं ब्रह्म निराकारं निर्गुणं बोधयेत् परं भासयन् ब्रह्मभावं च दीपो दीपान्तरं यथा। गुरुप्रसादतः स्वात्मन् यात्मरामनिरीक्षणात् समतामुक्तिमार्गेण स्वात्मज्ञानं प्रवर्तते। स्फटिके स्फाटिकं रूपं दर्पणे दर्पणो यथा तथात्मनि चिदाकारम् आनन्दं सोऽहमित्युत। अङ्गुष्ठमात्रं पुरुषं ध्यायेत् च चिन्मयं हृदि तत्र स्फुरति यो भावः शृणु तत्कथयामि ते। अजोऽहं मरोऽहं च यनादिनिधनो ह्यहम् अविकारश्चिदानन्दो हणीयान् महतो महान्। अपूर्वमपरं नित्यं स्वयं ज्योतिर्निरामयं विरजं परमाकाशं ध्रुवम् आनन्दमव्ययम्। अगोचरं तथा गम्यं नामरूपविवर्जितं निशब्दं तु विजानीयात् स्वभावात् ब्रह्म पार्वती। यथा गन्धस्वभावत्वं कर्पूरकुसुमादिषु शीतोष्णत्वस्वभावत्वं तथा ब्रह्मणि शाश्वतम्। यथा निजस्वभावेन
कुण्डलकटकादयः सुवर्णत्वेन तिष्ठन्ति तथाहं ब्रह्म शाश्वतं स्वयं तथाविधो भूत्वा स्थातव्यं यत्र कुत्रचित् कीटभृङ्ग इव ध्यानात् यथा भवति तादृशः गुरुर्ध्यानेनैव नित्यं देहि ब्रह्ममयो भवेत् स्थितश्च यत्र कुत्रापि मुक्तौ सौ नात्र संशयः ज्ञानं वैराग्यमैश्वर्यं यशः श्रीः समुदारितं षड्गुणैश्वर्ययुक्तो हि भगवान् श्रीगुरुः प्रिय गुरुः शिवो गुरुर्देवो गुरुर्बन्धुः शरीरिणां गुरुरात्मा गुरुर्जीवो गुरुरन्यन्न विद्यते एकाकी निष्पृहः शान्तः चिन्तासुयादिवर्जितः बाल्यभावेन यो भाति ब्रह्मज्ञानी स उच्यते न सुखं वेदशास्त्रेषु न सुखं मन्त्रयन्त्रके गुरुः प्रसादादन्यत्र सुखं नास्ति महीतले चार्वाकवैष्णवमते सुखं प्राभाकरे नहि गुरुः पादान्तिके यद्वत् सुखं वेदान्तसम्मतं न तत्सुखं सुरेन्द्रस्य न सुखं चक्रवर्तिनां यत्सुखं वीतरागस्य मुनेरेकान्तवासिनः नित्यं ब्रह्मरसं पीत्वा तृप्तो यः परमात्मनि इन्द्रं च मन्यते रङ्कं नृपाणां तत्र का कथा यतः परमकैवल्यं गुरुमार्गेण वै भवेत् गुरुभक्तिरतिः कार्य सर्वदा मोक्षकाङ्क्षिभिः एक एव द्वितीयोऽहं गुरुवाक्येन निश्चितः एवमभ्यस्यता नित्यं न सेव्यं वै वनान्तरम् अभ्यासान्निमेषणैव समाधिमधिगच्छति आजन्मजनितं पापं तत्क्षणादेव नश्यति गुरुर्विष्णुः सत्त्वमयो राजसश्चतुराननः तामसो रुद्ररूपेण सृजत्यवतिहन्ति च तस्यावलोकनं प्राप्य सर्वसङ्गविवर्जितः एकाकी निष्पृहः शान्तः स्थातव्यं तत्प्रसादतः सर्वज्ञपदमित्याहुर्देहि सर्वमयो भुवि सदानन्दः सदा शान्तो रमते यत्र कुत्रचित् यत्रैव तिष्ठते सोऽपि सदेशः पुण्यभाजनः मुक्तस्य लक्षणं देवि तवाग्रे कथितं मया यद्यप्यधीतनिगमः षडङ्गागमः प्रिये अध्यात्मादीनि शास्त्राणि ज्ञानं नास्ति गुरुं विना शिवपूजारतो वापि विष्णुपूजारतो अथवा गुरुतत्त्वविहीनश्चेत् तत्सर्वं व्यर्थमेव हि सर्वं स्यात् सफलं कर्म गुरुदीक्षाप्रभावतः गुरुलाभात् सर्वलाभो गुरुहीनस्तु बालिशः तस्मात् सर्वप्रयत्नेन सर्वसङ्गविवर्जितः विहाय शास्त्रजालानि गुरुमेव समाश्रयेत् ज्ञानहीनो गुरुत्याज्यो मिथ्यावादी विडम्बकः स्वविश्रान्तिं न जानाति परशान्तिं करोति किं शिलायाः किं परं ज्ञानं शिलासङ्घप्रतारणे स्वयं तर्तुं न जानाति परं निस्तारयेत् कथं न वन्दनीयास्ति कष्टं दर्शनाद्भ्रान्तिकारकः वर्जयेत्तान् गुरून् दूरे धीरानेव समाश्रयेत् पाखण्डिनः पापरता नास्तिका भेदबुद्धयः स्त्रीलम्पटा दुराचारः कृतघ्ना बकवृत्तयः कर्मभ्रष्टः क्षमानष्टः निन्द्यतर्कैश्च वादिनः कामिनः क्रोधिनश्चैव हिंस्राश्चण्डाः शठास्तथा ज्ञानलुप्ता न कर्तव्या महापापास्तथा प्रिये एभ्यभिन्नो गुरुः सेव्य एकभक्त्या विचार्य च सत्यं सत्यं पुनः सत्यं धर्मसारं मयोदितं गुरुगीता समं स्तोत्रं नास्ति तत्त्वं गुरुः परम् अनेन यद्भवेत् कार्यं तद्वदामि तव प्रिये लोकोपकारकं देवि लौकिकं तु विवर्जयेत् लौकिकाधर्मतो याति ज्ञानहीनो भवार्णवे ज्ञानभावे च यत्सर्वं कर्मनिष्कर्म शाम्यति
इमां तु भक्तिभावेन पठेद्वै शृणुयादपि लिखित्वा यत्प्रसादेन तत्सर्वं फलमश्नुते। गुरुगीतामिमां देवी हृदि नित्यं विभावय महाव्याधिगतिर्दुःखैः सर्वदा प्रजपेन्मुदा। गुरुगीताक्षरैकैकं मन्त्रराजमिदं प्रिये अन्ये च विविधा मन्त्राः कलां नार्हन्ति षोडशीम् अनन्तफलमाप्नोति गुरुगीता जपेन तु। सर्वपापहरा देवी सर्वदारिद्र्यनाशिनी अकालमृत्युहन्त्री च सर्वसङ्कटनाशिनी यक्षराक्षसभूतादि चोरव्याघ्रविघातिनी सर्वोपद्रवकुष्ठादि दुष्टदोषनिवारिणि। यत्फलं गुरुसान्निध्यात् तत्फलं पठनात् भवेत् महाव्याधिहरा सर्वविभूतिः सिद्धिदा भवेत्। अथवा मोहने वश्ये स्वयमेव जपेत् सदा मोहनं सर्वभूतानां बन्धमोक्षकरं परं देवाराज्ञां प्रियकरं राजनं वशमानयेत्। मुखस्तम्भकरं चैव गुणानां च विवर्धनं दुष्कर्मनाशनं चैव तथा सत्कर्मसिद्धिदम् असिद्धं साधयेत् कार्यं नवग्रहभयापहं दुःस्वप्ननाशनं चैव सुस्वप्नफलदायकम्। मोहशान्तिकरं चैव बन्धमोक्षकरं परं स्वरूपज्ञाननिलयं गीताशास्त्रमिदं शिवे। यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चयं नित्यं सौभाग्यदं पुण्यं तापत्रयकुलापहं सर्वशान्तिकरं नित्यं तथा वन्ध्यासुपुत्रदम् अवैधव्यकरं स्त्रीणां सौभाग्यस्य विवर्धनम् आयुरारोग्यमैश्वर्यं पुत्रपौत्रप्रवर्धनं निष्कामजापि विधवा पठेन्मोक्षमवाप्नुयात्। अवैधव्यं सकामा तु लभते चान्यजन्मनि सर्वदुःखभयं विघ्नं नाशयेत्तापहारकं सर्वपापप्रशमनं धर्मकामार्थमोक्षदं। यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं लिखित्वा पूजयेद्यस्तु मोक्षश्रियमवाप्नुयात्। गुरुभक्तिर्विशेषेण जायते हृदि सर्वदा जपन्ति शाक्ताः सौराश्च गाणपत्याश्च वैष्णवाः शैवाः पाशुपताः सर्वे सत्यं सत्यं न संशयः। जपं हीनासनं कुर्वन् हीनकर्मा फलप्रदं गुरुगीतां प्रयाणैव सङ्ग्रामे रिपुसङ्कटे जपं जयमवाप्नोति मरणे मुक्तिदायिका सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रेण संशयः। गुरुमन्त्रो मुखे यस्य तस्य सिद्ध्यन्ति नान्यथा दीक्षया सर्वकर्माणि सिद्ध्यन्ति गुरुपुत्रके भवमूलविनाशाय चाष्टपाशनिवृत्तये। गुरुगीताम्भसि स्नानं तत्त्वज्ञः कुरुते सदा सर्वशुद्धः पवित्रोऽसौ स्वभावाद्यत्र तिष्ठति तत्र देवगणाः सर्वे क्षेत्रपीठे चरन्ति च आसनस्थाशयाना वा गच्छन्तिष्ठन्तोऽपि वा अश्वारूढाः गजारूढाः सुषुप्ता जाग्रतोऽपि वा शुचिभूता ज्ञानवन्तो गुरुगीतां जपन्ति ये तेषां दर्शनसंस्पर्शात् पुनर्जन्म न विद्यते। कुशदुर्वासने देवी यासने शुभ्रकम्बले उपविश्य ततो देवी जपेदेकाग्रमानसः शुक्लं सर्वत्र वै प्रोक्तं वश्ये रक्तासनं प्रिये पद्मासने जपे नित्यं शान्तिवश्यकरं परं वस्त्रासने च दारिद्र्यं पाषाणे रोगसम्भवः मैदिन्यां दुःखमाप्नोति काष्ठे भवति निष्फलं कृष्णाजिने ज्ञानसिद्धि मोक्षश्रीव्याघ्रचर्मणि कुशासने ज्ञानसिद्धि सर्वसिद्धिस्तु कम्बले आग्नेयां कर्षणं चैव वायव्यां शत्रुनाशनं नैऋत्यां दर्शनं चैव ईशान्यां ज्ञानमेव च। उदं मुखः शान्तिजापे
वश्ये पूर्वमुखस्तथा या मे तु मारणं प्रोक्तं पश्चिमे च धनागमः। अथ तृतीयोऽध्यायः। अथ काम्यजपस्थानं कथयामि वरानने सागरान्ते सरित्तीरे तीर्थे हरिहरालये शक्तिदेवालये गोष्ठे सर्वदेवालये शुभे वटस्य धात्रमूले वा मठे वृन्दावने तथा पवित्रे निर्मले देशे नित्यानुष्ठानतोऽपि वा निर्वेदनेन मौनेन जपमेतत्समारभेत्। जापेन जयमाप्नोति जपसिद्धिं फलं तथा हीनकर्म त्यजेत् सर्वं गर्हितस्थानमेव च श्मशाने बिल्वमूले वा वटमूलान्तिके तथा सिद्ध्यन्ति कानके मूले चूतवृक्षस्य सन्निधौ आकल्पजन्मकोटीनां यज्ञव्रततपः क्रियाः ताः सर्वाः सफला देवी गुरुसन्तोषमात्रतः मन्दभाग्याय शक्ताश्च ये जनानानुमन्वते गुरुसेवासु विमुखाः पच्यन्ते नरकेषु च विद्याधनं बलं चैव तेषां भाग्यं निरर्थकं येषां गुरुकृपा नास्ति अधो गच्छन्ति पार्वती धन्या माता पिता धन्यो गोत्रं धन्यं कुलोद्भव धन्या च वसुधा देवी यत्र स्यात् गुरुभक्तता। शरीरमिन्द्रियं प्राणं चार्थः स्वजनबन्धुतां मातृकुलं पितृकुलं गुरुरेव न संशयः गुरुर्देवो गुरुर्धर्मो गुरौ निष्ठा परं तपः गुरुः परतरं नास्ति त्रिवारं कथयामि ते समुद्रे वै यथा तोयं क्षीरे क्षीरं घृते घृतं भिन्ने कुम्भे यथाकाशं तथात्मा परमात्मनि तथैव ज्ञानवान् जीवः परमात्मनि सर्वदा ऐक्येन रमते ज्ञानी यत्र कुत्र दिवानिशं गुरुसन्तोषणादेव मुक्तो भवति पार्वती अणिमादेषु भोक्तृत्वं कृपया देवी जायते सामेन रमते ज्ञानी दिवा वा यदि वा निशि एवं विधो महामौनि त्रैलोक्यसमतां व्रजे गुरुभावः परं तीर्थम् अन्यतीर्थं निरर्थकं सर्वतीर्थमयं देवी श्रीगुरुश्चरणाम्बुजं कन्याभोगरता मन्दः स्वकान्तायाः पराङ्मुखः अतः परं मया देवी कथितन्न मम प्रिये अभक्ते वञ्चके धूर्ते पाखण्डे नास्तिकादिषु मनसापि न वक्तव्या गुरुगीता कदाचन गुरवो बहवः सन्ति शिष्यवित्तापहारकः तमेकं दुर्लभं मन्ये शिष्यरित्तापहारकम्। चातुर्यवान् विवेकी च अध्यात्मज्ञानवान् शुचिः मानसं निर्मलं यस्य गुरुत्वं तस्य शोभते गुरवो निर्मलाः शान्ताः साधवो मितभाषिणः कामक्रोधविनिर्मुक्ताः सदाचारा जितेन्द्रियः सूचकादिप्रभेदेन गुरवो बहुधा स्मृताः स्वयं सम्यक् परीक्षाथ तत्त्वनिष्ठं भजेत् सुधि वर्णजालमिदं तद्वद् बाह्यशास्त्रं तु लौकिकं यस्मिन् देवी समभ्यस्तं स गुरुः सूचकः स्मृतः वर्णाश्रमोचितां विद्यां धर्माधर्मविधायिनीं प्रवक्तारं गुरुं विद्धि वाचकस्त्विति पार्वती पञ्चाक्षर्यादिमन्त्राणाम् उपदेष्टा तु पार्वती स गुरुर्बोधको भूयात् उभयोरयमुत्तमः मोहमारणवश्यादि तुच्छमन्त्रोपदर्शिनं निषिद्धगुरुरित्याहुः पण्डितास्तत्त्वदर्शिनः अनित्यमिति निर्दिश्य संसारे सङ्कटालयं वैराग्यपथदर्शीयः स गुरुर्विहितः प्रिये तत्त्वमस्यादिवाक्यानाम् उपदेष्टा तु पार्वती कारणाख्यो गुरुः प्रोक्तो भवरोगनिवारकः सर्वसन्देहसन्दोह निर्मूलनविचक्षणः जन्ममृत्युभयज्ञो यः स गुरुः परमो मतः बहुजन्म कृतात् पुण्य
लभ्यते सो महागुरु लब्ध्वामुं न पुनर्याति शिष्यः संसारबन्धनम् एवं बहुविधा लोके गुरवः सन्ति पार्वती तेषु सर्वप्रयत्नेन सेव्यो हि परमो गुरुः। पार्वत्योवाच स्वयं मूढा मृत्युभीतः सुकृताद्विरतं गतः दैवानिषिद्धगुरुगा यदि तेषां तु का गतिः। श्रीमहादेवोवाच निषिद्धगुरुशिष्यस्तु दुष्टसङ्कल्पदूषितः ब्रह्मप्रलयपर्यन्तं न पुनर्याति मर्त्यताम्। शृणोतत्त्वमिदं देवि यदा स्याद्विरतो नरः तदा सावधिकारीति प्रोच्यते श्रुतमस्तकः। अखण्डैकरसं ब्रह्म नित्यमुक्तं निरामयं स्वस्मिन् सन्दर्शितं येन स भवेदस्य देशिकः। जलानां सागरो राजा यथा भवति पार्वती गुरूणां तत्र सर्वेषां राजयं परमो गुरुः। मोहादिरहितः शान्तो नित्यतृप्तो निराश्रयः तृणीकृतब्रह्म विष्णु वैभवः परमो गुरुः। सर्वकालविदेशेषु स्वतन्त्रो निश्चलसुखी अखण्डैकरसास्वाद तृप्तो हि परमो गुरुः। द्वैताद्वैतविनिर्मुक्तः स्वानुभूतिप्रकाशवान् अज्ञानान्धतमश्चेत्ता सर्वज्ञः परमो गुरुः। यस्य दर्शनमात्रेण मनसः स्यात् प्रसन्नता स्वयं भूयाद्धृतिशान्तिः स भवेत् परमो गुरुः। स्वशरीरं शवं पश्यन् तथा स्वात्मानमद्वयं यः स्त्रीकनकमोहग्नः स भवेत् परमो गुरुः। मौनी वाग्मीति तत्त्वज्ञो द्विधा भूशृणु पार्वती न कश्चिन्मौनिना लाभो लोकेऽस्मिन् भवति प्रिय। वाग्मितुत्कटसंसार सागरोत्तारणक्षमः यतोऽसौ संशयच्छेत्ता शास्त्रयुक्त्यनुभूतिभिः। गुरूणां जपाद्देवी बहुजन्मार्जितान्यपि पापानि विलयं यान्ति नास्ति सन्देहमन्वपि। कुलं धनं बलं शास्त्रं बान्धवास्योदरायिमे मरणेनोपयुज्यन्ते गुरोरेको हि तारकः। कुलमेव पवित्रं स्यात् सत्यं स्वगुरुसेवया तृप्ताः सुसकला देवा ब्रह्माद्या गुरुतर्पणात्। स्वरूपज्ञानशून्येन कृतमप्यकृतं भवेत् तपोजपादिकं देवी सकलं बालजल्पवत्। न जानन्ति परं तत्त्वं गुरुदीक्षा पराङ्मुखः भ्रान्तः पशुसमायेते स्वपरिज्ञानवर्जितः। तस्मात् कैवल्यसिद्ध्यर्थं गुरुमेव भजेत् प्रिये गुरुं विना न जानन्ति मूढास्तत्परमं पदम्। भिद्यते हृदयग्रन्थि छिद्यन्ते सर्वसंशयाः क्षीयन्ति सर्वकर्माणि गुरुः करुणया शिवे। कृताया गुरुभक्तिस्तु वेदशास्त्रानुसारतः मुच्यते पातकाद्घोरात् गुरुभक्तो विशेषतः। दुस्सङ्गं च परित्यज्य पापकर्म परित्यजेत् चित्तचिह्नमिदं यस्य तस्य दीक्षा विधीयते। चित्तत्यागनियुक्तश्च क्रोधगर्वविवर्जितः द्वैतभावपरित्यागी तस्य दीक्षा विधीयते। एतल्लक्षणसंयुक्तं सर्वभूतहिते रतं निर्मलं जीवितं यस्य तस्य दीक्षा विधीयते। अत्यन्तचित्तपक्वस्य श्रद्धाभक्तियुतस्य च प्रवक्तव्यमिदं देवि ममात्मप्रीतये सदा। सत्कर्मपरिपाकाच्च चित्तशुद्धस्य धीमतः साधकस्यैव वक्तव्या गुरुगीता प्रयत्नतः। नास्तिकाय कृतघ्नाय दाम्भिकाय शठाय च अभक्ताय विभक्ताय न वाचेयं कदाचन। स्त्रीलोलुपाय मूर्खाय कामोपहत चेतसे निन्दकाय न वक्तव्या गुरुगीता स्वभावतः। एकाक्षरप्रदातारं यो गुरुर्नैव मन्यते श्वानयोनिशतं गत्वा चाण्डालेष्वपि जायते।
गुरुत्यागाद्भवेन्मृत्युर्मन्त्रत्यागाद्दरिद्रता गुरुमन्त्रपरित्यागी रौरवं नरकं व्रजेत् शिवक्रोधाद् गुरुस्त्राता गुरुक्रोधात् शिवो नहि तस्मात् सर्वप्रयत्नेन गुरोराज्ञां न लङ्घयेत् सप्तकोटिमहामन्त्राश्चित्तविभ्रंशकारकः एक एव महामन्त्रो गुरोरित्यक्षरद्वयं न मृषा स्यादियं देवि मदुक्तिः सत्यरूपिणी गुरुगीतासमं स्तोत्रं नास्ति नास्ति महीतले गुरुगीतामिमां देवि भवदुःखविनाशिनीं गुरुदीक्षाविहीनस्य पुरतो न पठेत् क्वचित् रहस्यमत्यन्तरहस्यमेतन्न पापिना लभ्यमिदं महेश्वरि अनेकजन्मार्जितपुण्यपाकात् गुरोस्तु तत्त्वं लभते मनुष्यः सर्वतीर्थावगाहस्य सम्प्राप्नोति फलं नरः गुरुः पादोदकं पीत्वा शेषं शिरसि धारयन् गुरुपादोदकं पानं गुरुरुच्चिष्टभोजनं गुरुर्मूर्तिः सदा ध्यानं गुरुर्नाम्नः सदा जपः गुरुरेको जगत्सर्वं ब्रह्मविष्णु शिवात्मकं गुरुः परतरं नास्ति तस्मात् सम्पूजयेद् गुरुं ज्ञानं विना मुक्तिपदं लभ्यते गुरुभक्तितः गुरुः समानतो नान्यत् साधनं गुरुमार्गिणां गुरुः कृपाप्रसादेन ब्रह्मविष्णु शिवादयः सामर्थ्यमभजन् सर्वे सृष्टिस्थित्यन्तकर्मणि मन्त्रराजमिदं देवि गुरुरित्यक्षरद्वयं स्मृतिवेदपुराणानां सारमेव न संशयः यस्य प्रसादादहमेव सर्वं मय्येव सर्वं परिकल्पितं च इत्थं विजानामि सदात्मरूपं तस्याङ्घ्रिपद्मं प्रणतोऽस्मि नित्यम् अज्ञानतिमिरान्धस्य विषयाक्रान्तचेतसः ज्ञानप्रभाप्रदानेन प्रसादं कुरु मे प्रभो।